नमस्काराः सुहृदः सिद्धान्तकौमुद्याः वादिप्रकरणपाठे अद्य 62-तमे भवतां समेषां स्वागतम् अस्ति। विगते पाठे फणगतौ इति धातोः सर्वेषु लकारेषु रूपाणि निगदितानि। तत्र या पंक्तिरस्ति सा पंक्तिः व्याख्यातुम् अवशिष्टा, सा इदानीं व्याख्यातुं प्रयत्यते। का पंक्तिरस्ति? ग्रन्थे लिखितं ग्रन्थकारेण नेति निवृत्तम् असंभवात् निषेधात् पूर्वम् असौ न पठितः फणादि कार्यानुरोधात्। अस्याः पंक्तेः आशयः कः? प्रश्नः अस्ति, फणगतौ इति पाठः मित्वनिषेध विधानानन्तरं वर्तते। न कम्यमि च माम् अनेन मित्वनिषेधः क्रियते। ततः शमो दर्शने यमो परिवेषणे स्खदिरव परिभ्यां च। अनया चतुःसूत्र्या मित्वस्य निषेधो विधीयते। तदनन्तरम् इदं पठितं फणगतौ। तत्र एवं प्रतीयते यत् अत्रापि न कम्यमि च माम् इति गणसूत्रात् यथा शमो दर्शने इत्यादिषु अनुवृत्तं न इति पदं तत्र तथैव अत्रापि अनुवर्तेत। तो यदि फणगतौ इत्यत्रापि न इति पदम् अनुवर्त्यते तर्हि गतौ अर्थे फणधातोः मित्वस्य निषेधः स्यात्। परन्तु निषेधस्तु भवति प्राप्तेः। प्राप्तिं विना निषेधो न भवति। निषेधो व्यर्थः यदि क्रियते तर्हि। प्राप्तौ सत्यां निषेधः क्रियते तर्हि स निषेधः सार्थको भवति। तो यदि फणधातोः मित्वं प्राप्तं स्यात् तदा मित्वस्य निषेधः कर्तव्यो भवेत्। परन्तु फणधातोस्तु मित्वं प्राप्तमेव न। केन प्राप्तम्? घटादित्वात् घटादयो मितः इत्यनेन प्राप्तम् इति यदि उच्यते तर्हि वक्तव्यं यदि घटादयो मितः इत्यनेन मित्वम् इष्टं स्यात् तर्हि अस्य पाठः घटादयो मितः इति गणसूत्रात् पूर्वमेव कर्तव्यो भवेत्। घटचेष्टायाम् इत्यारभ्य स्वन अवतंक्षणे इति धातु पर्यन्तं तांस्तान् धातून् पठित्वा अनन्तरम् उक्तं घटादयो मितः। तर्हि के मितः? घटादयः स्वनान्ताः ये धातवः ते मितः। यदि अस्यापि घटादयो मितः इत्यनेन मित्वम् इष्टं स्यात् तर्हि अस्य पाठः कुत्र कर्तव्यो भवेत्? घटादयो मितः इति पाठात् प्राक् स्वन अवतंक्षणे इति धातोः अनन्तरम् एव अस्य पाठः कर्तव्यो भवेत्। किन्तु तथा पाठस्तु न कृतः। तेन ज्ञायते यत् अस्य मित्वं
प्राप्तं नास्ति। अतः यदा प्राप्तिरेव नास्ति तदा निषेधः कथं भविष्यति। तेन इदं स्वीकर्तव्यं यत् अत्र न कम्यमि च माम् इति गणसूत्रात् न इति पदं नानुवर्तते। तर्हि अस्य मित्वं भवति, कथं भवति? घटादयो मितः इति सूत्रात् मितः इति पदम् अनुवर्त्य तत्र मितः इति पदे बहुवचनान्तत्वमस्ति, तस्य विभक्ति विपरिणामेन एकवचनान्ततां विधाय फण गतौ मित इत्यर्थो विधेयः। गतौ अर्थे फण धातुः मित भवति। तेन अत्र मित इत्येव अनुवर्त्यते, न तु न इति पदम् अनुवर्त्यते असंभवात्। तदेव उक्तं नेति निवृत्तं न कम्यमि च माम् इति सूत्रात् न इति पदं यत् अनुवर्तमानम् आसीत् स्खदिरभिपरिभ्यां च इति गणसूत्र पर्यन्तं तत् न इति पदम् अत्र निवृत्तं अनुवर्तते, न अत्र अपितु निवर्तते। कस्मात् कारणात् न अनुवर्तते? तत्र कारणं दत्तम् असंभवात्। मित्वस्य प्राप्तिं विना निषेधस्य संभवाभावात्। तर्हि किम् अनुवृत्तम् अत्र? मित् इत्येव पदम् अनुवृत्तं विभक्ति विपरिणामेन एकवचनान्ततां विधाय। अतः गतौ अर्थे फण धातुः मिद् भवति इत्येव अर्थः स्वीकार्यः। तदा पुनः प्रश्नो भविष्यति, यदि अस्य फण धातोः मित्वम् इष्टमस्ति तर्हि अस्य पाठः निषेध विधेः प्रागेव कर्तव्यः। न कम्यमि च माम् इति गणसूत्रात् प्रागेव स्वन अवतंशने इत्यनन्तरम् एव वा अस्य पाठो विधेयः स्यात्। किमर्थं? निषेधकाण्डानन्तरम् अस्य पाठः क्रियते। निषेधकाण्डानन्तरं पाठेन तु एतदेव अनुमीयते यत् अत्र निषेधः कर्तव्यः मित्वस्य, परन्तु निषेधो न संभवति मित्वस्य प्राप्तेरभावात्। तदा तु मित्वार्थं पूर्वमेव, कस्मात् पूर्वं? निषेधारम्भात् पूर्वमेव अस्य पाठः कथं न कृतः? तत्रैव पाठः विधेयः इति प्रश्नः स्यात्। स प्रश्नोपि समाहितः आचार्येण निषेधात् पूर्वम् असौ न पठितः। असौ फण धातुः न कम्यमि च माम् इति निषेधारम्भात् प्राक् न पठितः। तत्र कारणं किं? कारणम् उच्यते फणादि कार्यानुरोधात्। यदि न कम्यमि च माम् इति सूत्रात् प्राक् फण धातुः पठ्येत तर्हि फणादयः धातवः ये सन्ति तेषु कम्यमि चमादयः धातवः अपि समाहिताः भवेयुः। तर्हि फणादिगण प्रयुक्तं यत् कार्यम् एत्वाभ्यासलोपरूपं फणां च शब्दानाम् इत्यनेन विधीयते तत् कार्यं कम्यमि चमादीनाम् अपि सप्तानां प्राप्तं भवेत्। परन्तु तेषां फणादि प्रयुक्तं कार्यं नेष्टम्। अपितु फणधातोः अनन्तरं यः राजधातुः, भ्राजधातुः, भ्राषधातुः, भ्लाषधातुः, श्यमुधातुः, स्वनधातुः एते सप्तधातवः सन्ति। एतेषां फणादि प्रयुक्त कार्यं हेत्वाभ्यास लोपरूपम् इष्टमस्ति। तद् यथा स्यात्। येषां
फणादि प्रयुक्त कार्यम इष्टम राजादीनां तेषामेव भवेत् येषां नेष्टम कम्यादीनां तेषां न भवेत् एतदर्थम अस्य धातोः पाठः अत्रैव इष्टः। अतः फणादिगण प्रयुक्त कार्यानुरोधेन अस्य अत्र पाठः क्रियते। फणादि कार्यानुरोधात् इति पदेन समाधानं कृतम्। एवं च इदं स्पष्टं जातं यत् फणगतौ इति पाठेन फणधातोः मित्वं भवति, मित्वनिषेधो न भवति। अग्रे फणां च शब्दानां इति सूत्रं य एव व्याख्यातं। तस्य उदाहरणानि अपि ग्लिट् लकारे दत्तानि। उभयपक्षे हेत्वाभ्यास लोपपक्षे अपि रूपाणि उक्तानि, हेत्वाभ्यास लोपाभावपक्षे अपि रूपाणि उक्तानि। किंच अन्येष्वपि लकारेषु एकैकं रूपम् उक्तमेव। अतः अग्रे शरणीयम्। अग्रे अस्ति बृत्। बृत् इति पदस्य अर्थः अस्ति घटादिः समाप्तः। समाप्त्यर्थकात् बृतुवर्तने इति धातोः कर्तरि क्विपि प्रत्यये सति बृत् इति प्रातिपदिकं भवति। तस्मात् सौ बृत् इति रूपम्। अस्य बृत् शब्दस्य अर्थो भवति समाप्तः। बृत् अर्थात् समाप्तः। कः समाप्तः? समाप्तिः कस्य जाता? तत्र उच्यते घटचेष्टायाम् इत्यारभ्य ये घटादयः धातवः उक्ताः तेषां घटादीनां धातूनाम् अत्र समाप्तिर्जाता। अग्रे ये धातवः वक्ष्यन्ते ते घटादिषु नान्तर्भविष्यन्ति। एतत् पर्यन्तम् एव घट धातुम् आरभ्य फण धातु पर्यन्तम् एव पठिताः ये धातवः ते घटादयः सन्ति इति ज्ञातव्यम्। बृत् घटादिः समाप्तः। फणेः प्रागेव बृत् इत्येके। अत्र घटादि पाठ विषये एकं मतं तु इदं यत् फण धातु पर्यन्तं घटादयः धातवः वर्तन्ते, परन्तु आचार्याणाम् अत्र अन्यदपि मतं वर्तते। तत् किं? केचन आचार्याः वदन्ति यत् फण धातुः घटादौ नान्तर्भवति। फण धातोः प्रागेव घटादिः समाप्तः, घटादिगणः पूर्णतां यातः। फण धातुः घटादौ नास्ति। तस्मात् कारणात् अत्र मित् इत्यपि नानुवर्तते। यथा न इति नानुवर्तते तथैव मित् इत्यपि नानुवर्तते। अर्थात् अयं धातुः मित् न भवति। यदि मित् न भवति तर्हि णौ यत् रूपं मित्वपक्षे उक्तं फणयति इति तद् रूपं न स्वीकार्यम्, अपितु मित्वाभावात् ह्रस्वाभावे फाणयति इत्येव रूपं भवति तेषां मते। एवं च मतभेदेन रूपद्वैविध्यं जातं। येषां मते फणधातु पर्यन्तं घटादिः, तेषां मते अस्य धातोः मित्वात् णौ उपधाह्रस्वेन फणयति इति रूपं सिद्ध्यति। येषां मते फण धातोः प्रागेव घटादिः समाप्तः, तेषां मते फण धातोः मित्वाभावात् ह्रस्वाभावे फाणयति इत्येव रूपं भवति। तन्मते फाणयति इत्येव। एवं च फण धातु विषये या पंक्तिरासीत् सापि व्याख्याता। रूपाणि अपि पूर्वमेव निगदितानि। अतः अग्रे
घटादि गणसमाप्त्यनन्तरम् अन्ये धातवः उच्यन्ते। इदं तु स्मर्तव्यं यत् फणादिः प्रचलति। फण धातुम् आरभ्य स्वन शब्दे इति धातुपर्यन्तं ये सप्त धातवः सन्ति ते फणादयः सन्ति। तेषां फणां च सप्तानाम् इति सूत्रेण एत्वाभ्यासलोपौ भवतः। तदनुसारमेव रूपं वक्तव्यं स्यात्। धातुरस्ति राज्री दीप्तौ। राज्री इत्यत्र रडिकारस्य इत्संज्ञा भवति। इत्संज्ञायां सत्यां लोपो भवति। राजधातुः वर्तते। स ऋडिकारः स्वरितः वर्तते। तस्मात् अयं धातुः स्वरितेत् भवति। स्वरितेत्वस्य फलमस्ति उभय पदसिद्धिः। स्वरितइतः कर्तृभिप्राये क्रियाफले। स्वरितेतः ईतश्च ये धातवः तेभ्यो धातुभ्यः कर्तृगामिनी क्रियाफले आत्मनेपदम्, अन्यथा परगामिनी क्रियाफले परस्मैपदम् अपि भवति। तेन स्वरितेतः धातवो भवन्ति उभयपदिनः। अयं राजधातुः उभयपदी अस्ति। तदनुसारमेव रूपं वक्तव्यं। प्रथमं परस्मैपदे लटि लकारे धातोः लटि तिपि शपि सम्मेलने राजति, राजतः, राजन्ति, राजसि, राजथः, राजथ, राजामि, राजावः, राजामः। आत्मनेपदे राजते, राजेते, राजन्ते, राजसे, राजेते, राजध्वे, राजे, राजावहे, राजामहे। लिटि लकारे परस्मैपदेपि आत्मनेपदेपि फणां च सप्तानाम् इत्यनेन विकल्पेन एत्वाभ्यासलोपौ भवतः। तत्र प्रश्नो भविष्यति यत् एत्वाभ्यासलोपविधानं तु अस्ति यत्र धातौ अत् ह्रस्वः अकारो भवति तत्र। राजधातौ तु अत् नास्ति, आकारः अस्ति। अत् शब्देन तपरत्वात् ह्रस्वः उच्चार्यमाण समकालः ह्रस्वः अकारः गृह्यते। तो यत्र धातौ असंयुक्त हल मध्यस्थः ह्रस्वः अकारो भवति तस्यैव धातोः अकारस्य एत्वं भवति। राजधातौ तु ह्रस्वः अकारो नास्ति, अतः एत्वं कथं भविष्यति? तस्य प्रश्नस्य मनसि स्थितस्य समाधानम् अपि कृतम् आचार्येण। अत इत्यनुवृत्तावपि विधान सामर्थ्यात् आत एत्वम्। एते सम्यक्। प्रश्नस्तु सम्यगेव। अतः एक हल मध्ये नादेशादेर लिटि इति सूत्रात् अतः इति पदं तु अनुवर्तते, सत्यं। तथापि अतः इति पदस्य अनुवृत्तौ सत्याम् अपि फणधातौ ह्रस्वः अकारः अस्ति, तस्य अकारस्य एत्वं भवति। राजधातौ, भ्राजधातौ, भ्राशधातौ, भ्लाशधातौ च एतेषु चतुर्षु धातुषु ह्रस्वः अकारो नास्ति। अतः एतेषु धातुषु विद्यमानस्य आकारस्य एत्वं कथं भविष्यति इति प्रश्नस्य उत्तरं दातव्यं। तदुत्तरम् अस्ति विधान सामर्थ्यात्। विधानं कृतं। किं विधानं कृतं? फणादीनां सप्तानां धातूनां एत्वाभ्यास लोपो भवतः। फणादिषु सप्तसु धातुषु एते चत्वारः धातवः सन्ति, राज, भ्राज, भ्राश, भ्लाश। तत्र अत् नास्ति। अतः अभावे यदि एत्वाभ्यास लोपो न भविष्यतः, एत्वेन सहैव अभ्यास लोपः अस्ति।
एत्वम् अभ्यासलोपश्च पृथक् पृथक् नास्ति। यत्र एत्वं तत्रैव अभ्यासलोपः। यदि अभ्यासलोपो न भविष्यतः तदा फणादिषु एतेषां धातूनां पाठो व्यर्थो भविष्यति। फणां च सप्तानाम् इत्यत्र फणाम् इत्यत्र बहुवचनग्रहणं, सप्तानाम् इति पदग्रहणं च व्यर्थं भविष्यति। अतः आचार्येण फणादीनां सप्तानां धातूनां यद एत्वाभ्यासलोप विधानं कृतम् यच्च फणादिषु राजादीनां धातूनां पाठः कृतः तस्य सामर्थ्यात्। फणादिषु राजादीनां पाठ सामर्थ्यात् किंच फणादीनां सप्तानां एत्व विधान सामर्थ्यात्। अतः अभावेपि ह्रस्वाकाराभावेपि दीर्घस्यापि आकारस्य एत्वं भवति। एत्व सहचरितः अभ्यासलोपश्च भवति। एवं प्रकारेण अत्र एत्वाभ्यासलोपौ निर्विघ्नं भवत एव। समाधानं जातम्। अतः इत्यनुवृत्तावपि, अतः इति नानुवर्तते इति तु न, अतः इति पदं तु अनुवर्तते एव। पण धातुः अकारः अस्ति, अग्रे स्यमु धातुः अकारः अस्ति, स्वन धातुः अकारः अस्ति, त्रिषु धातुषु अकारः अस्ति, चतुर्षु अकारो नास्ति, आकारोऽस्ति। अतः इत्यनुवृत्तौ अपि विधान सामर्थ्यात् एत्वाभ्यासलोप विधान सामर्थ्यात् आत एत्वम् आकारस्यैव एत्वं भवति। तर्हि लिटि लकारे रूपाणि प्रथमं परस्मैपदे एत्वाभ्यासलोप पक्षे वक्तव्यानि। रराज रेजतुः रेजुः, रेजिथ रेजथुः रेज, रराज रेजिव रेजिम। एत्वाभ्यासलोपाभावे रराज रराजतुः रराजुः, रराजिथ रराजथुः रराज, रराज रराजिव रराजिम। परस्मैपदे एतानि रूपाणि। तथैव आत्मनेपदे, आत्मनेपदेपि प्रथमम् एत्वाभ्यासलोपपक्षे रेजे रेजाते रेजिरे, रेजिषे रेजाथे रेजिध्वे, रेजे रेजिवहे रेजिमहे। ततः एत्वाभ्यासलोपाभावे रराजे रराजाते रराजिरे, रराजिषे रराजाथे रराजिध्वे, रराजे रराजिवहे रराजिमहे। अग्रे लुटि परस्मैपदे राजिता राजितारौ राजितारः, राजितासि राजितास्थः राजितास्थ, राजितास्मि राजितास्वः राजितास्मः। आत्मनेपदे राजिता राजितारौ राजितारः, राजिताशे राजिताशाते राजिताद्वे, राजिताहे राजितास्वहे राजितास्महे। लिटि परस्मैपदे राजिष्यति, आत्मनेपदे राजिष्यते। लोटि परस्मैपदे राजतु राजतात राजतां राजन्तु, राज राजतात राजतं राजत, राजानि राजाव राजाम। आत्मनेपदे राजतां राजेतां राजन्तां राजस्व राजेतां राजध्वं, राजै राजावहै राजामहै। लङि परस्मैपदे अराजत, आत्मनेपदे अराजत। विधिलिङि परस्मैपदे राजेत, आत्मनेपदे राजेत। आशीर्लिङि परस्मैपदे राज्यात्, परस्मैपदे राज्यात्, आत्मनेपदे राजिशिष्ट। लुङि परस्मैपदे अराजीत, आत्मनेपदे अराजिष्ट। लृङि परस्मैपदे अराजिष्यत्, आत्मनेपदे अराजिष्यतः। एवं च उभयोरपि पदयोः अस्य धातोः रूपाणि उक्तानि। अत्रैव भवतु पाठविरामः। ओम शांति शांति शांति।